श्रीमद्भागवत महात्म्य अथ द्वितीयोऽध्यायः। नारदवाच वृथा खेदयसे बाले अहो चिन्तातुरा कथं श्रीकृष्णचरणाम्भोजं स्मरं दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकश्मलात् पालिता गोपसुन्दर्यः स कृष्णः क्वापि नो गतः। त्वं तु भक्तिः प्रिया तस्य सततं प्राणतोऽधिका त्वया हूतस्तु भगवान् याति नीचगृहेष्वपि। सत्यादि त्रियुगे बोध वैराग्यौ मुक्तिसाधकौ कलौ तु केवला भक्तिर्ब्रह्मसायुज्यकारिणी इति निश्चित्य चिद्रूपः सद्रूपां त्वां ससर्जः। परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा। त्वां तदा ज्ञापयत् कृष्णो मद्भक्तान् पोषयेति च अङ्गीकृतं त्वया तद्वै प्रसन्नो भूद्धरिस्तदा। मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च। भूमौ भक्ता विपोषाय छायारूपं त्वया कृतं मुक्तिं ज्ञानं विरक्तिं च सहकृत्वा गता भुवि। कृता द्विद्वापरस्यान्तं महानन्देन संस्थिता कलौ मुक्तिः क्षयं प्राप्ता पाखण्डामयपीडिता। त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च। पुत्रीकृत्य त्वयेमौ च पार्श्वे स्वस्यैव रक्षितौ उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव तथापि चिन्तां मुञ्च त्वमुपायं चिन्तयाम्यहम्। कलिना सदृशः कोऽपि युगो नास्ति वरानने तस्मिंस्त्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यद्धर्मस्तिरस्कृत्य पुरस्कृत्य महोत्सवान् तदा नाहं हरेर्दासो लोके त्वां न प्रवर्तये। त्वदन्विताश्च ये जीवा भविष्यन्ति कलाविह पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं। येषां चित्ते वसेद् भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वासुरोऽपि वा भक्तियुक्ता मनस्कानां स्पर्शने च प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा हरिर्हि साधयते भक्त्या प्रमाणं तत्र गोपिकाः। नृणां जन्म सहस्रेण भक्तौ प्रीतिर्हि जायते कलौ भक्तिः कलौ भक्तिर्भक्त्या कृष्णः पुरस्थितः। भक्तिद्रोहकरा ये च ते सीदन्ति जगत्त्रये दुर्वासा दुःखमापन्नः पुरा भक्त विनिन्दकः। अलम व्रतैरलं तीर्थैरलं योगैरलं मखैः अलम ज्ञानकथालापैर्भक्तिरेकैव मुक्तिदा। सूतवाच इति नारद निर्णीतं स्वमाहात्म्यं निशम्य सा सर्वांगपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत। भक्तिरुवाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचिद्विमुञ्चामि
चित्ते स्थास्यामि सर्वदा कृपालूनां त्वया साधो मदबाधा ध्वंसिता क्षणात् पुत्रयोश्चेतना नास्ति यतो बोधय बोधय सूतवाच तस्या वचः समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधनमारेभे कराग्रेण विमर्दयन् मुखं संयोज्य कर्णान्ते शब्दः मुच्चैः समुच्चरण ज्ञान प्रबुध्यतां शीघ्रं रे वैराग्य प्रबुध्यताम् वेद वेदांत घोषैश्च गीता पाठैर्मुहुर्मुहुः बोध्यमानौ तदा तेन कथञ्चित्तोत्थितौ बलात् नेत्रैरनवलोकन्तौ जृम्भन्तौ शालशावुभौ बकवत्पालितौ प्रायः शुष्ककाष्ठा समाङ्गकौ क्षुतक्षामौ तौ निरीक्षैव पुनः स्वापपरायणौ ऋषिर्चिन्तापरो जातः किं विधेयं मयेति च अहो निद्रा कथं याति वृद्धत्वं च महत्तराम चिन्तयन्नीति गोविन्दं स्मरयामास भार्गव व्योमवाणी तदैवाबभून् मारिषे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः एतदर्थं तु सतकर्मा सुरर्षे त्वां समाचर तत्ते कर्मा विधास्यन्ति साधवः साधुभूषणा सत्कर्माणि कृते तस्मिन् सनिद्रा वृद्धता नयो गमिष्यति क्षणात् भक्तिः सर्वतः प्रसरिष्यति इत्याकाशवचः स्पृष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन् नारदवाच अनयाकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत् तयो क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभाषया सूतवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तः श्रूयते सर्वैः किञ्चिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुर दुरज्ञेयमिति चापरे मूकीभूतास्तथा नेतु कियन्तस्तु पलायिताः हाहाकारो महानासीत् त्रैलोके विस्मयावहः वेद वेदांत घोषैश्च गीता पाठैर्विबोधिताम भक्ति ज्ञान विरागाणां नोदतिष्ठन्त्रिकं यदा उपायो न परोस्तीति कर्णे कर्णे जपन् जनाः योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तु मितरैरिह मानुषैः एवमृषिगणैः पृष्टैर्निर्नियोक्तं दुरासदम् ततश्चिन्तातुरसोऽथ बदरीवानमागतः तपश्चरामि चात्रेति एतदर्थं कृतनिश्चयः तावत् दर्शनं पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासा नुवाच मुनिसत्तमा नारदवाच इदानीं भूरिभागेन भवद्भिः संगमो भवत् कुमारा ब्रुवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायान संयोक्ताः पूर्वेषामपि पूर्वजा सदा वैकुण्ठनिलया हरिकीर्तन तत्पराः लीलामृतरसोन्मत्ताः कथामात्रैकजीविनः हरिः शरणमेवं हि नित्यं येषां मुखे वचः अतः काल समादिष्टा
जरायुष्मान्न बाधते। येषां भ्रूभङ्गमात्रेण द्वारपालौ हरेः पुरा भूमौ निपतितौ सद्यो यत्कृपातः पुरं गतौ। अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरैः। अशरीरगिरोक्तं यत् किं साधनमुच्यताम अनुष्ठेयं कथं तावत् ब्रुवन्तु सविस्तराम। भक्ति ज्ञान विरागाणां सुखमुत्पद्यते कथाम स्थापनं सर्ववर्ष्णेषु प्रेमपूर्वं प्रयत्नतः। कुमारा ऊचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह। उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि। अहो नारद धन्योऽसि विरक्तानां शिरोमणिः सदा कृष्ण दासानामग्रणीर्योर्भास्करः। त्वयि चित्रं न मन्तव्यं भक्त्यर्थं अनुवर्तिनि घटते कृष्णदासस्य भक्तेः संस्थापना सदा। ऋषिर्भिर्बहवो लोके पन्थानः प्रकटीकृताः श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलप्रदाः। वैकुण्ठसाधकः पन्था स तु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते। सत्कर्म तव निर्दृष्टं व्योमवाचा तु यत् पुरा तदुच्यते शृणु स्वाद्य स्थिरचित्तः प्रसन्नधिः। द्रव्ययज्ञस्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्याययज्ञाश्च ते तु कर्म विसूचकाः। सत्कर्मसूचको नूनं ज्ञानयज्ञः स्मृतो बुधैः। श्रीमद्भागवतालापः स तु गीतः शुकादिभिः। भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् व्रजिष्यति द्वयः कष्टं सुखं भक्तिर्भविष्यति। प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वनेः कलेर्दोषा इमे सर्वे सिंहशब्दात्मका इव। ज्ञानवैराग्यसंयुक्ता भक्तिः प्रेम रसावहा प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति। नारद उवाच वेद वेदांत घोषैश्च गीता पाठैः प्रबोधितं भक्ति ज्ञान विरागाणां नोदतिष्ठन्त्रिकं यदा। श्रीमद्भागवतालापात् कथं बोधमेष्यति तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे। छिन्दन्तु संशयं ह्यैनं भवन्तो मोघदर्शनाः विलम्बो नात्र कर्तव्यः शरणागतवत्सलाः। कुमारा ऊचुः वेदोपनिषदां सारात् जाता भागवती कथा अत्युत्तमा ततो भाति पृथग्भूता फलाकृतिः। आम्रमूलाग्ररसस्तिष्ठन् नास्ते न स्वाद्यते यथा स भूयः सम्पृथग्भूतः फले विश्वमनोहरः। यथा दुग्धे स्थितं सर्पी न स्वादायोपकल्प्यते पृथग्भूतं हि तद्द्रव्यं देवानां रसवर्धनम्। इक्षूणामपि मध्यान्तं शर्करा वाप्यतिष्ठति पृथग्भूता च सात्मिष्ठा तथा भागवती कथा। इदं भागवतं नाम पुराणं ब्रह्म संहितं भक्ति ज्ञान विरागाणां स्थापनाय प्रकाशिताम। वेदांत वेद सुशास्त्रे गीताया अपि कर्तरि परितापवस्ति व्यासे मुह्यत् ज्ञान सागरे।
तदा त्वया पुरा प्रोक्तं चतुश्लोका समन्वितं तदीयश्रवणात् सद्यो निर्बाधो बादरायणः तत्र ते विस्मयः केन यतः प्रश्न करो भवान् श्रीमद्भागवतं श्रव्यं शोकदुःखविनाशनं नारद उवाच यद्दर्शनं च विनिहन्त्यशुभानि सद्यः श्रेयस्तनोति भवदुःखदवार्तितानां निःशेषशेषमुखगीतकथैकपानाः प्रेमप्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्मसमर्जितेन सतसंगमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकार नाशं विधाय हि ततो दयते विवेकः। जय जय श्री पद्म पुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये कुमार नारद संवादो नाम द्वितीयोत्सवः। श्री श्री कृष्णार्पणमस्तु। श्री श्री बालमुकुंदार्पणमस्तु।